पंचदश दिनात्मिका राष्ट्रीय कार्यशाला इयम्। अस्यां कार्यशालायां वयं द्वितीयदिने स्मः। द्वितीयदिने अस्मिन् पाठः अधुना आरभ्यते। अस्माकं कृते पाठयितुं समागताः सन्ति अस्माकं गुरुचरणाः प्रोफेसर डॉक्टर TSR स्वामिनः। तानहं सम्प्रार्थये स्वीय सौकर्यानुगुणं पाठस्य आरम्भं कुर्वन्तु इति। अस्मद्गुरुपरम्परायै नमः। यः सामान्यतः मुमुक्षुभिः यत् ज्ञातव्यं भवति, अवश्य ज्ञातव्यं यद् भवति तदधिकृत्य तत्र उक्तमाचार्यैः। जीवात्म परमात्मस्वरूप विवेकः आवश्यकः। एवम् उपायोऽपि ज्ञातव्यः। उपायश्च उपासनात्मकं ज्ञानम् इत्येवं रीत्या बहवः विषयाः अभिहिताः। अधुना किमुच्यते, अत्र जीवात्मस्वरूपं ज्ञातव्यम् इत्युक्तं खलु। तर्हि किमिदं जीवात्मस्वरूपम् इति चेत् तद्विषये वक्तुं प्रभवन्ति आचार्याः। जीवात्मनस्वरूपं देव मनुष्यादि प्रकृति परिणाम विशेष रूप नानाविध भेदरहितं ज्ञान आनंदैक गुणं तस्य एतस्य कर्मकृत देवादिभेदे अपध्वस्ते स्वरूपभेदः वाचाम् अगोचरः स्वसंवेद्यः ज्ञानस्वरूपम् इत्येतावदेव निर्देश्यम्। तच्च सर्वेषाम् आत्मनां समानम् इति श्रीसूक्तिः। अत्र जीवात्मस्वरूपं कीदृशं भवति इति चेत् अत्र ह्यः एव अभिहितं। किं नाम, अस्माकं तु शरीरप्राप्तिः तत्तत् कर्मानुगुणमेव भवति इति। तत्तत् पुण्यपापरूपकर्मानुगुणं भवति। अतः शरीरं तावत् आत्मस्वरूपं नैव भवति इति। एवञ्च तादृशभेदः आत्मस्वरूपे नास्ति। देवमनुष्यादि प्रकृतिपरिणाम, यतः प्रकृतेः सूक्ष्मावस्था तावत् प्रलयदशायाम् अस्ति। अधुना तु स्थूलदशा भवति, सृष्टिदशा। स्थूलावस्थायां तु अधुना प्रकृतिः शरीररूपेण परिणता भवति। अतः देवमनुष्यादि रूपम् अस्माकं प्राप्तं। किं नाम, शरीरत्वेन प्राप्तं तावदेव। परन्तु तादृशभेदः जीवस्वरूपे नास्ति इत्युच्यते। देवमनुष्यादि प्रकृतिपरिणाम विशेषरूप नानाविध भेदरहितं, एतादृशभेद एव नास्ति। तदुक्तं विष्णुपुराणेऽपि उक्तम्। अत्र तथात्मा प्रकृतेः संगात् अहं मानादिदूषितः भजते प्राकृतान् धर्मान् अन्यस्तेभ्योऽपि सोऽव्ययः इति। सः अव्ययः इति। यदा प्रकृतेः संगात् सम्बन्धादेव अहं मनुष्यः अहं देवः इत्याकारक अहङ्ग्रहादि दूषितः भवति। अतः प्राकृतान् धर्मान् च प्राप्नोति सः। परन्तु तेभ्यः देवादि शरीरसम्बन्धेभ्यः अन्यः अव्ययः नित्यः भवति। जीवात्मा। अदेव पुमान्न देवो न नरः न पशुर्न च पादपः शरीराकृतिभेदास्तु भूपैते कर्मयोनयः इत्यपि विष्णुपुराणे
अनुगृहीतः पराशर भगवता अतः अत्र शरीराकृतिभेद एव भवति न तु तदपि कर्मण आत्मस्वरूपे नास्ति इत्यर्थः अतः परन्तु किं कीदृशं भवति इति चेत् ज्ञानानन्दैकगुणं प्रजापतिवाक्ये य आत्मा प्रकटपात्मा वज्रो भृत्युर्विशोको जिगत्सा विपासः सत्यनाम सत्यसङ्कल्पः इति अष्टगुणकत्वं जीवात्मनः अस्ति तच्च उत्तरात् चेत् आविर्भूतस्वरूपस्तु इति सूत्रोक्तरीत्या मुक्तिदशायां भविष्यति इत्यनुगृहीतम् एवञ्च तादृशज्ञानानन्दैकस्वरूपं सत्य अत्र स्वरूपनिरूपकधर्माः इत्युच्यते खलु भगवतः स्वरूपनिरूपकधर्माः सत्यत्वं ज्ञानत्वम् अनन्तत्वम् आनन्दत्वम् अमलत्वम् इति तत्र अनन्तत्वं मात्रं स्वरूपे नास्ति जीवस्य स्वरूपे नास्ति अनन्तत्वं परन्तु स्वभावे अस्ति स्वभावे नाम धर्मभूतज्ञाने भवति इत्यर्थः इतरविषये नास्ति अतः अत्र ज्ञान आनन्दैकगुणं भवति इत्यर्थः अतः ज्ञान आनन्दैकगुणं ज्ञानमपि अस्ति आनन्दोऽपि अस्ति अस्य इत्युच्यते गुणम् इत्युक्तं गुणम् इति चेत् धर्मः इत्यर्थः अतः ज्ञानरूपधर्मोऽपि अस्ति आनन्दरूपधर्मोऽपि अस्ति इत्यर्थः ज्ञानस्य अवस्थाविशेष एव आनन्दः इत्यपि ह्यः अभिहितः तर्हि ज्ञानस्य अवस्थाविशेष एव इति चेत् कुतः ज्ञान आनन्दैकगुणम् इति भित्त्वा किमर्थं प्रदर्शनम् इति चेत् तत्र उच्यते आनन्दस्यैव भोग्यत्वं न तु ज्ञानस्य अवस्थातः भिन्नो भवति आनन्दः अन्यः ज्ञानं तु अन्यत् इति भिन्नं भवति अतः तत्र एतद्भेद स्थापनाय भोग्यत्वं कीदृशम् इति चेत् आनन्दत्वमेव भोग्यं भवति ज्ञानं तु तद् भोगसाधनं भवति इत्युच्यते अतः ज्ञानानन्दैकगुणम् इत्युच्यते सरि अस्तु नाम एवं तादृशस्य शरीरभेदः कथम् आगतः इति चेत् तस्य एतस्य कर्मकृत देवादिभेदे अपद्वस्ते कर्मकृत देवादिभेदः अपद्वस्तश्चेत् अதாவது कर्मणा एव खलु भवति कर्मणा एव भवति अतः शरीरात् विमुक्तिः आवश्यकी एवञ्च एतादृशभेदः आत्मस्वरूपम् अन्यत् शरीरम् अन्यत् इति विवेकज्ञानपुरस्सरं भेदः अपद्वस्तश्चेत् स्वरूपभेदः तर्हि परस्परं जीवाः परस्परं भिन्ना भवन्ति चेत् तेषां स्वरूपभेदः कीदृशः कथं वक्तुं शक्यते इति चेत् तदुच्यते वाचाम् अगोचरः इत्येव भवति न तु वक्तुं नैव शक्यते परन्तु वाचाम् अगोचरः स्वसंवेद्यः स्वेनैव अवगन्तुं शक्यते इयं विशेषः अत्र मुक्तिदशायां जीवस्य स्वरूपभेदः अस्ति इत्युक्तं तत्र शरीरम् आवश्यकं चेत् अपेक्षितं चेत् भविष्यति नो चेत् नास्ति इत्येव तर्हि आत्मभेदः कथम् अवगन्तुं शक्यते सर्वेषाम् एकरूपत्वमेव खलु इति चेत् तदुच्यते स्वसंवेद्यम् इति स्वेनैव अवगन्तुं शक्यते न तु यथेष्टं
अत्र अद्वैतिवत् आत्मस्वरूपैक्यम् इत्येवं रीत्या नोच्यते अस्माभिः। परन्तु कथम् उच्यते इति चेत् वाचाम् अगोचरः भवति। अगोचरम् आत्मस्वरूपं वाचाम् अगोचरः स्वसंवेद्यः ज्ञानस्वरूपमेव तत् भवति। ज्ञानस्वरूपमेव तत् भवति इति उच्यते चेत् स्वयम् अवगम्यते इत्यर्थः। अतः तत्र आत्मैकसमधिगम्ये विषये प्रमाणं वक्तुं नैव शक्यते इत्यर्थः। लोके तु कथमस्ति इति चेत् प्रत्यक्षेण गृह्यते खलु, जीवात्मस्वरूपं गृह्यते। तत्र भेदः अस्ति चेत् कुतः स्वसंवेद्यत्वम् उच्यते, वाचाम् अगोचरत्वं कुतः उच्यते इति चेत् तत्र सम्मतिः। प्रत्यक्षेण किं गृह्यते नाम शरीरविशिष्टमेव वस्तु गृह्यते। शरीरविशिष्टमेव वस्तु गृह्यते, न तु आत्मस्वरूपं नैव गृह्यते। आत्मस्वरूपं गृह्यते इति नास्ति, प्रत्यक्षेण नैव तद्भवति। परन्तु अत्र साधारणतया अवगम्यते इत्येव अत्र उच्यते। तदेव विष्णुपुराणेऽपि अभिहितं। प्रत्यस्तमिदभेदं यत् सत्तामात्रमगोचरं वचसाम् आत्मसंवेद्यं तज्ज्ञानं ब्रह्मसंज्ञितम् इत्युच्यते। अतः वचसाम् आत्मसंवेद्यं प्रत्यस्त इदं भेदः तावत् प्रत्यस्तः नाम शरीरकृतभेदः अत्र प्रत्यस्तो भवति। परन्तु ज्ञानैकरसमेव आत्मस्वरूपं, तत्र भेदः तु स्वसंवेद्यः भवति इत्युच्यते अत्र। एवञ्च अत्र आत्मस्वरूपम् एतादृशम् इति अधुना अवगतम्। ज्ञानैकस्वरूपम् एवं ज्ञानैकगुणः, ज्ञानस्य अवस्थाभेदात् आनन्दादयोऽपि गुणाः अस्य सन्ति इति। एवं विवेकः ज्ञेयः। तत्र प्रकृतिसम्बन्धः कर्मकृतो भवति। अतः अत्र शरीरभेदोऽपि गृहीतः। अतः तत्कृतसुखदुःखाद्यनुभवोऽपि अस्ति। तद्विमुक्तये अत्र उपासनात्मकं ज्ञानं विधिस्थितम् इत्युच्यते। तदनन्तरं परमात्मनः स्वरूपं किम् इति अधुना विविच्यते। एवंविध चिदचिदात्मकप्रपञ्चस्य, अत्र चिदचिदात्मकप्रपञ्चः इति कथम् उक्तः इति चेत् पूर्वमुक्तं जीवस्वरूपनिरूपणावसरे जीवस्वरूपं शरीरात् भिन्नम् इत्युक्तम्। एवञ्च शरीरम् अचेतनम् उक्तम्, अचेतनम् इत्युक्तं भवति। अचेतनस्य च अत्र गणितत्वात् एतद्वयमपि चित् अचित्। एवञ्च एवंविध चिदचिदात्मकप्रपञ्चस्य चेतनाचेतनात्मकप्रपञ्चस्य उद्भव स्थिति प्रलय संसार निवर्तन एकहेतुभूतः इत्युच्यते। यतो वायमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्त्वयन्तविषं विशन्ति तत् ब्रह्म इत्युक्तम्। अतः जगत्कारणत्वं ब्रह्मत्वं, कारणत्वं नाम सृष्टिस्थिति प्रलयकारणत्वम् इत्युच्यते। तदपेक्षया जगत्कारणत्वम् इति मास्तु, सर्वकारणत्वं ब्रह्मत्वम् इति लक्षणम्। सर्वकारणत्वम् इति उच्यते चेत् अत्र उद्भव स्थिति प्रलय संसार निवर्तन अथवा मोक्षहेतुत्वं तदुच्यते। अत्र श्रीमति भाष्ये अखिलपूर्णजन्मस्तेम भङ्गादि इति आदिशब्दः अस्ति। आदिशब्देन अन्तर्यामित्वं तन्नियमनं च गृहीतम्। तदनन्तरं व्रातरक्षैकदीक्षे इति द्वितीयपादे अनुगृहीतम्।
व्रातरक्षैकदीक्षा इति रक्षायाम् एका दीक्षा भगवतः अस्ति। अतः मोक्षहेतुत्वमपि एष ह्येव आनन्दयाति इत्युच्यते खलु। अतः मोक्षहेतुत्वमपि ब्रह्मलक्षणे अन्तर्गतं भवति। अतः सर्वकारणत्वम् इति वक्तव्यम्। एवञ्च उद्भवस्थितिप्रलयसंसार निर्वर्तन एकैक निर्वर्तनैक हेतुभूतः भवतेयम्। पूर्वोक्तरीत्या समस्तहेय प्रत्यनीकतया अत्र सत्यत्वज्ञानत्व अनन्तत्व आनन्दत्व अमलत्वानि स्वरूपनिरूपकत्व धर्मत्वेन व्यवहृतानि भवन्ति। अत्र हेयप्रत्यनीकतया यदि अमलत्वम् अत्र उक्तं भवति इत्युच्यते। एवञ्च हेयप्रत्यनीकतया अनन्तकल्याणैकतानतया च एवञ्च कल्याणैकतानत्वम् अनन्तकल्याणैकतानत्वं तत्र इयत्ता नास्ति इत्युच्यते। एवञ्च ब्रह्म उभयलिङ्गम् इत्युक्तं भवति। एवञ्च अनन्तकल्याणैकतानतया च स्वेतर समस्त वस्तु विलक्षण स्वरूपः स्वेतर समस्त वस्तु विलक्षण स्वरूपः लोके विद्यमानेषु पदार्थेषु ये ये धर्माः सन्ति एवं यानि च स्वरूपाणि भवन्ति तेभ्यः सर्वेभ्यः अयं विलक्षणः भवति इत्युच्यते। नाम अत्र अनेन किमुच्यते सर्वान्तरात्मा भगवान् इत्युच्यते। सर्वान्तरात्मा इति चेत् तर्हि यदि अस्मत् शरीरे भगवान् वसति तदानीम् एतत् शरीरानुगुण सुखदुःखादि भोगव्यवस्था कथं जीवस्यैव क्रियते इति चेत् इति प्रश्नः आगच्छति। तत्र संभोगप्राप्तिरिति चेत् न वैशेष्यात् इति सूत्रकारैः स्पष्टमभिहितम्। एवञ्च तत्र वैशेष्यं नाम किम् इति चेत् कर्मवश्यत्व अकर्मवश्यत्वरूप स्वभावविशेष वैशेष्यात् इत्युक्तम्। अत्र कर्मवश्यत्वम् अस्माकं, भगवतस्तु अकर्मवश्यत्वमेव। अतः अकर्मवश्यत्वं भगवतः अस्ति खलु। अतः सर्वेष्वपि जीवराशिषु भगवान् अन्तर्गतः यद्यपि भवति अन्तर्यामित्वेन अवस्थितः तथापि तद्धर्मैः अस्पृष्टो भवति इत्युच्यते। अतः स्वेतरसमस्तवस्तुविलक्षणस्वरूपः अतः तस्य सम्बन्धः एव नास्ति इत्युच्यते। एवम् अनवधिकातिशय असङ्ख्येय कल्याणगुणगणः अनवधिकत्वम् एवं निरतिशयत्वम् अनवधिकत्वं निस्सीमत्वम् इत्युच्यते। अतिशयत्वं लोके विद्यमानपदार्थापेक्षया, परन्तु तस्य निरतिशयत्वम् एतादृश अतिशयः इतरेषु गुणेषु नैव दृश्यते। अतः तादृश असङ्ख्येय कल्याणगुणगणः इति। एवञ्च निस्सीमत्वं निर्दिशयत्वम् असङ्ख्येयत्वं कल्याणगुणानां भवति, गुणगणानां भवति इत्युच्यते। अत्र श्रीमद्रहस्यत्रयसारे आचार्यैः मूलमन्त्राधिकारे अत्र प्रणवेन नमसा एवं चतुर्थ्यन्तेन नारायणपदेन च ये ये कल्याणगुणाः अत्र प्रतिपादिता भवन्ति यदि बहुधा वर्णितः भवति, अतः तत्सर्वं परिगणितं भवति। एतादृशगुणवान् भगवान् एकस्मिन् मन्त्र एव इति चेत् स च मन्त्रः किं स्वरूपनिरूपकमन्त्रः, सः व्यापकमन्त्रः इत्युच्यते। तत्रैव एतादृशाः असङ्ख्येयाः कल्याणगुणाः सन्ति चेत् परमात्मस्वरूपे
अत्र कीदृशाः गुणाः भवेयुः ते च सर्वात्मना असङ्ख्येया एव भवन्ति इत्युच्यते। अतः अनवधिकातिशय असङ्ख्येय कल्याण गुणगणः सर्वात्म परब्रह्म परज्योतिः परतत्व परमात्म सत् आदिशब्द भेदैः इत्युक्तम्। सर्वात्मत्वम् इत्युक्तम्। कुतः सर्वात्मत्वम् इति चेत् सामान्यतः जीवात्मनि अपि आत्मशब्दः प्रयुक्तः भवति, शरीरेऽपि आत्मशब्दः प्रयुक्तः, मनसि अपि शरीरशब्दः प्रयुक्तः। अत्र भगवद्गीतायाम् आत्मानम् आत्मना वेत्सि इत्युच्यते। आत्मनि इति शरीरं तत्र उक्तम्, आत्मानम् आत्मना इत्यनेन आत्मना मनसा इत्युच्यते। एवञ्च आत्मशब्दस्य बहुषु अर्थेषु प्रयोगः अस्ति। तथापि जीवात्मनि परमात्मनि च चेतनैकान्तत्वेन आत्मशब्दः प्रयुक्तो भवति। परन्तु सर्वात्मशब्दः किमर्थं प्रयुक्तः इति चेत् निरुपाधिक आत्मत्वम्। जीवः स्वशरीरं प्रति आत्मत्वेन व्यवह्रियते, परन्तु परमात्मानं प्रति शरीरमेव सः भवति। अतः तस्य शरीरत्वमपि अस्ति, परन्तु परमात्मनः सर्वथा आत्मत्वमेव अस्ति, आत्मत्व इतरधर्मः नास्ति इत्युच्यते। अतः सर्वात्मा इत्युच्यते। एवं परब्रह्म इत्युच्यते। ब्रह्मशब्दः स्याच्चैकस्य ब्रह्मशब्दवत् इति वेदधीरणे एवम् उक्तम्। ब्रह्मशब्दस्य बहवः अर्थाः। इदं ब्रह्म आयाति इति उच्यते चेत् जीवः आगच्छति इति नयमयूखमालिकायाम् इदं ब्रह्म आयाति इति जीवविषयकप्रयोगः प्रदर्शितः। एवम् अत्र एतद् ब्रह्म नाम रूपम् अन्नं च जायते इति प्रकृतावपि ब्रह्मशब्दः प्रयुक्तः भवति। प्रकृति त्रिगुणात्मके प्रधानेपि ब्रह्मशब्दः प्रयुक्तः। अस्मत् गुरुचरणैः ताताचार्यैः एकस्मिन् उपन्यासे एवम् अनुगृहीतम्। अत्र ब्रह्मघोषो अस्ति इत्युक्तम्। ब्रह्मघोषः नाम वेदघोषः भवति इत्यर्थः। ब्रह्मशब्देन वेदः उक्तः। यतः भगवद्गीतायां ब्रह्मशब्दः वेदे प्रतिपादितः। एवं भोग्यविषये ब्रह्मशब्दः, जीवविषये ब्रह्मशब्दः, एवं वेदान्तविचारे ब्रह्मशब्दः इति बहुषु अर्थेषु ब्रह्मशब्दः प्रयुक्तः भवति। अतः परब्रह्म इति उच्यते चेत् साक्षात् परमात्मन्येव अयं शब्दः अन्वेति इत्युच्यते। अतः परब्रह्म। एवं परज्योतिः, ज्योतिषां ज्योतिषी तं देव ज्योतिषां ज्योतिः इति बृहदारण्यकोपनिषदस्ति। ज्योतिषां ज्योतिः इति ज्योतिषां ज्ञान उपकरणभूतानाम् इन्द्रियाणामपि ज्योतिः भवति। उपकारकः प्रकाशकः परमात्मा भवति इति तत्र उच्यते। अतः ज्योतिः परज्योतिः इति। अयं च शब्दः परब्रह्म, सर्वात्मशब्दः, परज्योतिशब्दः, परतत्त्वशब्दः सर्वेपि शब्दाः अत्र नारायण अनुवाके प्रतिपादिताः भवन्ति। एतान् सर्वानपि शब्दान् प्रतिपाद्य ते च सर्वेपि शब्दाः श्रीमन्नारायणे एव पर्यवस्यन्ति इति तत्र प्रतिपादितम्। अतः परतत्त्व परमात्म सत् आदिशब्दभेदैः, आदिशब्देन आकाश इत्यादि शंभु हिरण्यगर्भ शब्दाः सर्वेपि तत्र गृह्यन्ते। अखिल वेदांत वेद्यः भगवान् नारायणः पुरुषोत्तमः इति अन्तर्यामि स्वरूपम् इत्युच्यते। आचार्यैः वरदराजपञ्चाशति एवम् अनुगृहीतम्।
सामान्य बुद्धिजनकाश्च सदादिशब्दाः तत्त्वान्तरभ्रमकृतश्च शिवादिवाचः नारायणे त्वैकरीश वहन्त्यनन्यम् अन्वर्थवर्त्यपरिकल्पितम् ऐककण्ठ्यम् इत्यनुगृहीतम्। एवञ्च अत्र नारायणे एव इमे सर्वेऽपि शब्दाः पर्यवस्यन्ति, तत्रैव मुख्यकल्पः। इतरेषु पदार्थेषु यद्यपि शब्दाः प्रयुज्यन्ते परन्तु ते शब्दाः औपचारिका एव भवन्ति, अतः परमात्मनः स्वरूपम् एवं भवति। स्वरूपनिरूपकधर्मत्वेन सत्यत्वज्ञानत्व अनन्तत्व आनन्दत्व अमलत्वानि आनियुक्तानि तानि सर्वाण्यपि तस्मिन् अन्तर्भूतानि। एवं सः सर्वकारणं भवति, सर्वशब्दवाच्यः परमात्मा एव भवति। एतत् सर्वं किमर्थमिति चेत् अनन्तरम् उपपाद्यते आचार्यैः। एतदर्थमेव अद्वैतखण्डनावसरे एतत् सर्वम् उपपाद्यते। सर्वशब्दवाच्यत्वं परमात्मनः कथं भवति इति उच्यते। अतः भगवान् नारायणः स च पुरुषोत्तमः इति अन्तर्यामिस्वरूपम् इत्युच्यते। अन्तर्यामिनः स्वरूपम् इति। अन्तर्यामित्वं परमसिद्धान्तः इति वक्तव्यम्। तदर्थम् अन्तर्यामिनः स्वरूपम् इत्युक्तम्। तस्य च वैभवं कीदृशं भवति इति चेत् तस्य च वैभवप्रतिपादनपराः श्रुतयः स्वेदरसमस्तजगद्वस्तुजात अन्तरात्मतया। अत्र वैभवं नाम विभूतिः इत्यर्थः। विभूतिः नाम नियाम्यम् इत्यर्थः। तस्य नियमनविषये ये सन्ति ते सर्वेपि अत्र विभूतिशब्देन गृह्यन्ते इत्युच्यते। अत्र सर्वे विष्णोरेता विभूतयः इत्युच्यते। नान्तोऽस्य मम दिव्यानां विभूतीनां परन्तप इति भगवता स्वयम् अनुगृहीतम्। एवञ्च अत्र परमात्मनः विभूतिः कीदृशी भवति इति चेत् तस्य च वैभवप्रतिपादनपराः श्रुतयः स्वेतर समस्त चिदचिद्वस्तुजात अन्तरात्मतया न तदस्ति विना यस्य मया भूतं चराचरम् इति भगवतैव स्वयम् उपदिष्टम्। अतः तेन विना लोके किमुच्यते, तेन विना तृणमपि न चलति इत्युच्यते। परन्तु कुमारभरतदेशिकैः अधिकरणधारावळि व्याख्याने तेन विना तृणाग्रमपि न चलति इत्युक्तम्। तृणाग्रमपि, तृणाग्रस्य तादृशं सौक्ष्म्यं भवति। स्वयं अस्माकं श्वासः तत्र स्पृष्टश्चेदपि स्वयं चलेत्, परन्तु तादृशचलनमपि भगवत् संकल्पेन विना न भवति तच्यते। अतः तेन विना तृणाग्रमपि न चलति इति कुमारभरतदेशिकैः अनुगृहीतम्। एवञ्च तादृशी विभूतिः तदुच्यते। अत्र तस्य च वैभवप्रतिपादनपराः श्रुतयः स्वेतरसमस्तजगद्वस्तुजात अन्तरात्मतया। अन्तःप्रविष्टशास्त्रजनानां सर्वात्मा इति अन्तर्यामिश्रुतिः उच्यते। अतः तया श्रुत्या अवगम्यते किमिति नाम सर्वान्तरात्मा भगवान्, सर्वमपि तस्य नियाम्यम्, तस्य विभूतावेव सर्वम् अन्तर्भवति इत्युच्यते। अतः स्वेतरसमस्त चिदचिद्वस्तुजात अन्तरात्मतया निखिल नियमनं तत्शक्ति तदंश तद्विभूति तद्रूप तच्चरीर तत्तनु प्रभृतिभिः शब्दैः तत्सामानाधिकरण्येन च प्रतिपादयन्ति इति। अत्र पश्यन्तु, नियमनं शक्तिशब्देन उच्यते, विभूतिशब्देन, रूपशब्देन, शरीरशब्देन, तनुशब्देन च। अत्र एते शब्दाः सर्वेपि प्रकारे अन्वयं प्राप्नुवन्ति। एते शब्दे
एते सर्वेपि शब्दाः प्रकारो नाम विशेषणभूताः इत्यर्थः। विशेषणभूताः के? सर्वेपि जीवात्मानः। एवम् अचेतनपदार्थाः सर्वेपि ते सर्वेपि अंशत्वं यतः अंशोणानायोपदेशात् इत्यनेन उभयव्यपदेशात् अहिकुण्डलवत् पूर्वोद्वा इत्यनेन च चेतनाचेतनयोः परमात्मानं प्रति अंशत्वं तावत् साधितं सूत्रकारेण भगवता। अतः अंशत्वं तावत् सर्वदा चेतनाचेतनयोः सिद्धम्। तत्रापि अंशित्व असमानाधिकरणम् अंशत्वम्। अत्र लोके उच्यते खलु अयं विशेषण अंशः अयं विशेष्य अंशः इत्युच्यते। अतः भगवतोऽपि अंशत्वं स्याद्वा इति चेत् भगवतः अंशत्वं सर्वात्मना न भवति। अंशित्वमेव भगवतः अस्ति। अयं विषयः अद्वैतिभिः किमुच्यते? जीवः अंश इव अंशः इति वदन्ति ते। अंश इव अंशः इति। अस्माभिः अंश एव अंशः इत्युच्यते। अंश एव अंशः, जीवः अंश एव इति। तस्य अंशित्वं सर्वदा नैव भवति इति उच्यते। एवञ्च प्रकाराः वयं सर्वेपि विशेषणत्वेनैव वयं व्यवह्रियन्ते, विशेष्यत्वं नैव भवति। लोके अस्ति मच्छरीरं प्रति अहं विशेष्यम् इति, तदपि औपचारिकमेव। अनन्तरम् अत्रैव आगमिष्यति अन्तर्यामित्वम् उच्यते खलु भगवतः। तद् अन्तर्यामित्वं सद्वारकम् अद्वारकम् इति द्विधा विभक्तं भवति। तत् कथम् इति चेत् जीवद्वारक अनुप्रवेशः तदानीं सद्वारकत्वं, जीवाद्वारक स्वातन्त्र्येण स्वयम् अनुप्रवेशो भवति। इमा तिस्रो देवताः अनेन जीवेनात्मना अनुप्रवेश्य नामरूपे व्याघ्रवाणी इत्युच्यते एकत्र, तत्र सद्वारक अनुप्रवेशः। परन्तु अन्यत्र उच्यते खलु सो कामयत बहुस्यां प्रजा येति इदगुं सर्वमसृजत तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्च अभवत् इत्युच्यते। अत्र सद्वारकत्वम् अद्वारकत्वं यद् द्वयमपि अन्तर्यामित्वं तत्र उक्तं भवति। एवञ्च उभयमपि अत्र भवति इत्युच्यते। एवञ्च अंश इव अंशः इति अद्वैतिभिः अभिहितः। अस्माभिस्तु अंश एव अंशः, अंशित्व असमानाधिकरणम् अंशत्वम् इति अस्माकं सिद्धान्तो भवति इत्युच्यते। अतः तदंश तद्विभूति तन्नियाम्यम् इत्यर्थः। तद्रूपं नाम अस्माकं भगवानेव रूपं, भगवतः वयमेव रूपम् इत्युच्यते। श्री विश्वरूप प्रदर्शनावसरे पश्यामि देवांस्तव देवदेहे इत्युच्यते अर्जुनेन एकादशाध्याये। तत्र वयं सर्वे भगवतः दिव्य विश्वरूपे एकदेशे भवामः इत्येव तत्र उच्यते। अतः भगवतः रूपं वयं भवामः इति। तद्रूप तत्र उच्यते खलु एकान्ती व्यपदेष्टव्यः नैव ग्रामकुलादिभिः विष्णुना व्यपदेष्टव्यः तस्य सर्वं स एव हि इत्युच्यते। एवञ्च अस्माकं स्वरूपं सर्वं भगवदायत्तं भवति। अतः भगवन्तं निर्दिश्य तदनुगुणमेव अस्माभिः व्यवहारः कर्तव्यः इत्युच्यते। एवञ्च तद्रूप तच्छरीर तत्तनु प्रभृतिभिः नानाविधसम्बन्धाः उच्यन्ते। अस्माकं तत्र दोषो नास्ति अङ्गीक्रियते चेत्। अतः तत्तनु प्रभृतिभिः शब्दैः तत्सामानाधिकरण्येन च प्रतिपादयन्ति। सामानाधिकरण्यम् अत्र इयांशविशेषः। सामानाधिकरण्यं गतचूर्णिकायां
तत्त्वमसि अयमात्मा ब्रह्म य आत्मनितिष्ठन् आत्मनान्तरोऽयमात्मानो वेद एवं रीत्या वाक्यानि उपात्तानि भवन्ति। तत्र तत्त्वमसि अयमात्मा ब्रह्म इति जीव ब्रह्मणोः स्वरूपैक्यम् उपदिष्टमिव भाति, उपदिष्टमिव, परन्तु एवं नास्ति। तत्र सामानाधिकरण्यम् अस्ति। सामानाधिकरण्यं च अखण्डार्थ सामानाधिकरण्यं वा बाधितार्थ सामानाधिकरण्यं वा नास्ति, परन्तु सामानाधिकरण्यं शरीरात्मभावनिबन्धनमेव भवति। शरीरात्मभावनिबन्धनेनैव तत्त्वमसि इत्यत्र सामानाधिकरण्यम् अस्माभिः विविच्यते। एतच्च अस्माभिः नैव उच्यते, श्रुतिसिद्धमेव अस्माभिः प्रतिपाद्यते तावदेव। अतः तत्समानाधिकरण्येन च प्रतिपादयन्ति, अत्र वेदान्तवाक्यानि प्रतिपादयन्ति इत्यर्थः। एवं जीवात्मस्वरूपं भगवदेकशेषत्वं, परमात्मस्वरूपं सर्वशेषित्वं, सर्वान्तर्यामित्वम् इत्यादिकम् अत्र उक्तं भवति। अतः अत्र एतत् सर्वमपि भगवदायुक्तम् इति प्रदर्शने अत्र सिद्धान्तसारः तत्र उक्तः भवति। एतदनन्तरं पूर्वम् अशेषजतिवस्तुशेषणे शेषसायिने निर्मलानन्दकल्याणतये विष्णवे नमः इति श्लोके यः सिद्धान्तसारः अभिहितः स च सिद्धान्तसारः एतावता प्रपञ्चितः। अनन्तरं परं ब्रह्मैवाज्ञम् इति यद् इतर मतानां संक्षेपतः विवरणं कृतम्, एवं तन्निरसनं च अभिहितम्, एतत् सर्वम् अधुना निरूप्यते। अत्र किमिति नाम तस्य वैभवप्रतिपादनपराणां येषां सामानाधिकरण्यादीनां विवरणे प्रवृत्ताः केचन तत्र अन्तिमे पृष्ठे तत् सामानाधिकरण्येन तत्र सामानाधिकरण्यस्य द्वौ प्रकारौ वर्णितौ। वदन्तु। अत्र तत् शक्ति तदंश तद्विभूति तद्रूप तच्छरीर तत्प्रभृति शब्दैः तत् सामानाधिकरण्येन च प्रतिपादयन्ति इति वाक्यमस्ति। तत्र तत् सामानाधिकरण्येन इति अवसरे तत्र सामानाधिकरण्यस्य द्वौ प्रकारौ वर्णितौ अस्ति। सामानाधिकरण्येन द्वौ प्रकारौ वर्णितम्। कुत्र तत् सामानाधिकरण्येन च प्रतिपादयन्ति तत्र। सामानाधिकरण्येन च प्रतिपादयन्ति इति उक्तम्। सामानाधिकरण्येन अत्र विभूतिः इत्युक्तम्। विभूतिः नाम नियाम्यम् इत्यर्थः। तर्हि तत्र भगवद्गीतायाम् आदित्यानाम् अहं विष्णुः एवं रीत्या आदित्यानाम् अहं विष्णुः इत्युच्यते। एवम् अहम् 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 इति सर्वत्र सामानाधिकरण्यं निर्दिष्टं भवति। सामानाधिकरण्यं तद् एवं निर्दिष्टं चेत् अहम् आदित्यः, अहं चन्द्रः, अहं भृगुः, अहं धनञ्जयः, पाण्डवानां धनञ्जयः इत्युच्यते। तर्हि तत्र सामानाधिकरण्यं कथं भवति इति पृच्छ्यते चेत् तत्र समाधिः एवं भवति। सामानाधिकरण्यं च शरीरात्मभावनिबन्धनमेव अत्र सामानाधिकरण्यम्। अहं देवः, अहं मनुष्यः इति उच्यते। अहं देवः, अहं मनुष्यः, देवोऽहं मनुष्योऽहम् इत्यत्र सामानाधिकरण्यं कथं भवति वदन्तु। देवशब्देन देवशरीरवाच्यत्वं, देवशब्देन देवशरीरम् उच्यते। अहम् इत्यनेन प्रत्यगर्थः उच्यते। यदि प्रत्यगर्थः अहं शब्दवाच्यः, देवशब्दस्तु
देवशरीरवाची तदानीम् अत्र शरीर प्रत्यगर्तयोः कथं समानाधिकरण्यं तदनैव भवति खलु तत्र किं वक्तव्यं शरीरात्मभावनिबन्धनं समानाधिकरण्यम् इति वक्तव्यम् अत्र शरीर अर्थात् तत्र अपृथक्सिद्धसम्बन्धेन अस्माभिः भेदः नैव गृहीतः एवञ्च देवोऽहं मनुष्योऽहम् इति अत्र उच्यते देवोऽहं मनुष्योऽहम् इति शरीरात्मभावनिबन्धनः अत्र समानाधिकरण्यम् उच्यते एवमेव अत्र तत्त्वमसि इति उच्यते अयमात्मा ब्रह्म अहं ब्रह्मास्मि इति उच्यते एतादृशेषु स्थलेषु तच्छब्देन किमुच्यते त्वं शब्देन किमुच्यते तत् इत्यनेन शुद्धं ब्रह्म दिव्यात्मस्वरूपं त्वम् इत्यनेन श्वेतकेतुः तर्हि श्वेतकेतुशरीरी तद् ब्रह्म इत्युक्तं भवति तत्र एवमेव समानाधिकरण्यम् इत्युच्यते तत्र कः सन्देहः भवताम् न तत्र न सन्देहः कुत्र सन्देहः न सन्देहः गुरवः आचार्याः श्रीमद्भिः प्रतिपादितमासीत् अखण्डार्थसामानाधिकरण्यम् एवं बाधितार्थसामानाधिकरण्यम् इति प्रतिपादितम्। जी गुरुजी जी, ये जो गुरुजी ने बोला ना वो मुझे समझना था, वो मुझे नहीं पता चला कि वो दो प्रकार का, वो मुझे समझना है जो गुरुजी ने बोला ना अभी। किमपि तेषां सन्देहः नास्ति इति वदन्ति। संशयः नास्ति सन्देहः आपने बोला ना अखण्डितार्थ समानाधिकरण्यम् एवञ्च बाधितार्थसामानाधिकरण्यम्। बाधितार्थसामानाधिकरणं वो क्या है? उच्यते उच्यते अत्र पश्यतु लोके तत्त्वमसि इत्यस्ति तत्त्वमसि इति एवम् अयमात्मा ब्रह्म इत्युच्यते अयमात्मा ब्रह्म इत्यत्र आखण्डैकार्थसमानाधिकरण्यम् अत्र जीवात्मनोः द्वयोरपि ऐक्यं स्वरूपैक्यम् उच्यते स्वरूपैक्यम् उच्यते इति कृत्वा तत्र अखण्डैकार्थसमानाधिकरण्यम् इति वक्तव्यम् परन्तु स्थाणुश्चोरः इत्युच्यते स्थाणुः चोरः इति तत्र दृष्ट्वा अन्धकारे स्थाणुर्वा पुरुषो वा इति सन्देहः आगच्छति खलु तत्समये स्थाणुर्वा चोरो वा इति पृच्छ्यते चेत् वस्तुतः एक एव तत्र अस्ति पुरुषो वा स्थाणुर्वा यः कश्चन अस्ति परन्तु सन्देहः आगतः अनन्तरं सन्देहः निवृत्तः अयं चोर एव अथवा वृक्ष एव इति अवगम्यते एवञ्च बाधितः खलु एकः अर्थः बाधितः अत्र तत्त्वमसि इत्यत्र त्वम् इत्यनेन श्वेतकेतुः जीवात्मस्वरूपभेदः तत्र बाधितः अतः बाधार्थे समानाधिकरण्यम् इत्युच्यते अवगतो वा? आं गुरवः अवगतः? गुरुजी ये बात उपनिषद भाष्य में व श्री भाष्य में तो कहीं पे नहीं दिखाई देते। उपनिषद भाष्य मध्ये तत् प्रतिपादकम् अस्ति वा न? ग्रन्थे नास्ति अनन्तरम् अधुना अद्वैतवेदान्ते अत्र उच्यते अद्वैतवेदान्त सारः अत्र उच्यते जी गुरुजी तैः अङ्गीकृत एव अखण्डैकार्थसमानाधिकरण्यम् एवं बाधायां समानाधिकरण्यम् एतद्वयं च अद्वैतभिः अङ्गीकृतं तत्खण्डनं च अस्मत् सददूषण्यादिषु कृतप्रकाशिकायां च बहुधा खण्डितमस्ति तत् अतः अयं विषयः अनन्तरम् उच्यते एव आचार्यैः स्वानन्तरमेव भवति स्वानन्तरमेव भविष्यति तत् पश्यामः अधुना अवगतः? उपरि गच्छामि अहम्? आं गुरवः तस्य वैभवप्रतिपादनपराणां येषां सामानाधिकरण्यादीनां विवरणे प्रवृत्ताः केचन निर्विशेषज्ञानमात्रमेव ब्रह्म
तच्च नित्य मुक्त स्वप्रकाश स्वभावमपि तत्त्वमस्यादि सामानादिगणन्यावगत जीवैक्यम् इति ते वदन्ति। तस्य वैभव प्रतिपादन पराणां येषां तस्य इति नाम अत्र वेदश्रुतिभिः परमात्मा सर्वविलक्षणः इति प्रतिपन्नः। वेदश्रुतिभिः सर्वविलक्षणः परमात्मा इति अवगतः। अभेदश्रुतिभिः अत्र ऐक्यमिव तद्भवति, परन्तु गणकश्रुतिभिः अन्तर्यामश्रुतिभिः अत्र परस्परं शरीरात्मभावः तत्र प्रतिपादितः एवमस्ति। परन्तु येषां वाक्यानाम् अर्थः अन्यः इति वदन्ति इति। अत्र केचन इत्येव पदं प्रयुक्तम् आचार्यैः, अर्थात् अस्माभिः अवगम्यते। वैभवप्रतिपादनपराणां येषां सामानादिकरण्यादीनां विवरणे प्रवृत्ताः केचन निर्विशेष ज्ञानमात्रमेव ब्रह्म इत्युक्तम्। अस्मत् सिद्धान्ते ज्ञानं स्वरूपं भवति, एवं ज्ञानगुणकत्वमपि अङ्गीकृतम्। ज्ञानस्वरूपं ज्ञानगुणकं च ब्रह्म इत्युच्यते। यतः आनन्दो ब्रह्मेति व्यजानात् इत्युच्यते। अनन्तरम् अत्र आनन्दं ब्रह्मणो विद्वान् इत्यपि अस्ति, ब्रह्मणः आनन्दम् इत्यपि अस्ति। एवञ्च जीवस्य वा परमात्मनः वा ज्ञानस्वरूपमपि अस्ति, ज्ञानगुणकत्वमपि अस्ति इति अङ्गीकृतम्। परन्तु अत्र एते किं वदन्ति, ज्ञानमेव ब्रह्म, ज्ञानगुणकत्वं नास्ति इति अत्र वदन्ति। तदर्थम् अत्र एवम् आचार्याः निर्विशेषज्ञानमात्रमेव ब्रह्म इति वदन्ति। विशेषः नैव अङ्गीकृतः। तत्र निर्गुणं ब्रह्म इत्यपि वाक्यमस्ति। निर्गुणं ब्रह्म इत्यपि वाक्यमस्ति। एवं निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् इत्यादिकमपि वाक्यं श्रुतं भवति। एवञ्च अत्र ब्रह्म तावत् निर्गुणम्, एवं ज्ञानैकरसं तद्भवति इत्युच्यते। यतः बहुषु स्थलेषु अत्र यथा सैन्धवगणः कृष्णः अनन्तरो अबाह्यः कृष्णो रसगण एव, एवं वार अरेयमात्मा विज्ञानगण एव प्रज्ञानगण एव इत्युच्यते। विज्ञानगण एव प्रज्ञानगण एव इति। अतः ज्ञानैकरसत्वमेव आत्मा ब्रह्म इति तैः अङ्गीकृतम्। तच्च कीदृशं भवति इति चेत् नित्य मुक्त स्वप्रकाश स्वभावमपि। नित्यमुक्त नित्यं भवति ब्रह्म, नित्यमुक्तं भवति ब्रह्म, नित्यं स्वप्रकाशं च भवति। यतः ज्ञानमेव खलु, ज्ञानमिति चेत् स्वयं प्रकाशम् इत्यर्थः। अत एव स्वतः सिद्धा अनुभूतिः इति प्रयुक्ता आचार्यैः। अतः स्वतः सिद्धत्वं नाम स्वयं प्रकाशत्वम् इत्यर्थः। एवञ्च स्वप्रकाश स्वभावमपि तत्त्वमस्यादि सामानादिकरण्य अवगत जीवैक्यम् इति। जीव परमात्म स्वरूपैक्यम् अत्र उक्तं भवति इति। एवञ्च जीवस्वरूप परमात्मस्वरूप ऐक्यं स्वरूपैक्यम् उक्तं भवति इति। अत्र गतचूर्णिकायाम् एवम् अभिहितं, जीवः अंश एव इत्युक्तम्।
अंश एव अंशः इति। तत्र विशिष्टैक्य वस्तुनि विशिष्टैक्य एकदेशभूतं विशेषणम् अंशः इति तत्र उक्तम्। अत्र एते किं वदन्ति स्वरूपैकदेशत्वमेव अंशत्वम् इति। स्वरूपैकदेशत्वमेव अंशत्वम् इति एते वदन्ति। अतः तत्त्वमस्यादि सामानाधिकरण्य अवगत जीवैक्यम्, जीवस्य ऐक्यमेव। अत एव ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव न अपरः इत्यपि एकं वाक्यं तैः उच्यते। अतः जीवैक्यम्। एवं ब्रह्मैव अज्ञं बध्यते मुच्यते च इत्युच्यते। ब्रह्मैव अज्ञं भवति नाम अज्ञान बद्धं भवति इत्यर्थः। तदेव मुच्यते च। एवञ्च एवमागतं ब्रह्म अज्ञान सम्बन्धं भवति, तेन जीवाः कल्पिताः। तेषां जीवानां तत्त्वमस्यादि वाक्यार्थजन्ये ज्ञाने सति नाम आत्मैकत्व विज्ञाने प्राप्ते सति मुक्तिः भवति इति तैः उक्तं भवति। मुच्यते च। एवं निर्विशेष चिन्मात्रातिरेकी ईश ईशितव्यादि अनंत विकल्प रूपं कृष्णं जगत् मिथ्या इत्युक्तम्। अत्र चिन्मात्रातिरेकी इत्युक्तं। ज्ञानातिरेकी ज्ञानातिरिक्तं सर्वं मिथ्या। तेन ईश्वरः इति कोऽपि नास्ति। ईश्वरः अत्र आत्मा इति उच्यते चेत् आत्मशब्दः सप्रतियोगिकः। आत्मा इति चेत् कस्य आत्मा इति प्रश्नः आगच्छति। अत्र पुत्रः इति उच्यते चेत् कस्य पुत्रः, पिता इति चेत् कस्य पिता इति अवश्यं प्रश्नः आकाङ्क्षा उदेति। एवञ्च अत्र कस्य पुत्रः इति उच्यते खलु, एवं कस्य देहः कस्य आत्मा इति आगच्छति। एवं ईश्वरः इति उच्यते चेत् कस्य ईश्वरः, ईशितव्यम् इति चेत् कस्य ईशितव्यं, केन ईशितव्यम् इति प्रश्नः आगच्छति। एवं तर्हि सविशेषत्वम् अङ्गीकार्यं लोके। प्रपञ्चस्य सविशेषत्वं, ब्रह्मणः सविशेषत्वम् अङ्गीकार्यं। परन्तु श्रुतिः किं वदति, सदैव सौम्येदमग्रासीत् एकमेव अद्वितीयम् इत्युच्यते। अत्र अद्वितीय शब्देन गुणतोऽपि सद्वितीयतां न सहते इति वदन्ति ते। अतः आत्मधर्माः केऽपि न सन्ति, एवञ्च ब्रह्मधर्माः न सन्ति। ब्रह्मणि एव धर्माः न सन्ति चेत् जगति किं भवति, किमपि नास्ति इत्युच्यते। अतः चिन्मात्रातिरेकी ईश ईशितव्याति अनंत विकल्प रूपं लोके विकल्पः दृश्यते। अयं देवः, अयं मनुष्यः, अयं मृगः, अयं स्थावरः इति लोके विकल्पः दृश्यते। विकल्पास्पदं जगत् कृष्णं मिथ्या। अतः कश्चित् बद्धः कश्चित् मुक्तः इति इयं व्यवस्था न विद्यते इति। अत्र बहवः वादाः सन्ति। वादाः नाम अद्वैतवाद एव, तथापि तत्र एकमेव शरीरं बहवः आत्मानः इति कल्पिताः भवन्ति इति। एवम् एक एव आत्मा बहूनि शरीराणि इति वा एकः कल्पः। अनन्तरम् एक एव आत्मा एकमेव शरीरं, कदा कः विमुक्तः इति व्यवस्था अपि नास्ति। अतः कदा मुक्तः कदा बद्धः इत्यपि व्यवस्था नास्ति। एवं रीत्या बहवः पक्षाः तैः अङ्गीकृताः भवन्ति। एतत् सर्वं तत्काले समग्रम् अभवत्। अधुना तु ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः
इत्ययं विषये एव स्थापितः भवति। ह्यः उक्तं ब्रह्माज्ञानवादिपक्षः जीवाज्ञानवादपक्षः इति। अधुना तादृशवादपक्षोऽपि नास्त्येव। तादृशवादिनः नैव दृश्यन्ते खलु, अतः एवं नास्ति। सामान्यतः अद्वैतपक्षः इत्यस्ति, तावदेव। विवरणकारमतम् एवं, वामधिकारमतम् एवमेव अस्ति। अतः कश्चित् बद्धः कश्चिन् मुक्तः इति इयं व्यवस्था न विद्यते। एवम् इतः पूर्वं केचन मुक्ताः इति अयम् अर्थः मिथ्या। अधुना उक्तं खलु, इत्ययम् अर्थः मिथ्या। इतः पूर्वं कश्चन मुक्तः केचन मुक्ताः इत्यपि नियमो नास्ति। मुक्तः इत्येव नास्ति। कुतः इति चेत् एकजीववादः अङ्गीकृतश्चेत् अयमपि प्राचीन अद्वैतवादः इति वदन्ति कोत्तमङ्गलम् आचार्याः। तत्त्वमुक्ताकलापे अयं पक्षः आक्षिप्य समाहितः आचार्यैः। अत्र एकः किमर्थम् एवम् उच्यते इति चेत् केचन पूर्वं मुक्ताः इति उच्यन्ते चेत् एक एव खलु आत्मा, एक एव आत्मा इति चेत् कदा मुक्तः? यः कश्चन मुक्तश्चेत् सर्वेपि मुक्ता भवेयुः, परन्तु लोके नास्ति खलु। अधुनापि सुखदुःखादिकम् अनुभवन्ति सर्वेपि। अन्यच्च कस्मिन् शरीरे आत्मा अस्ति इत्यपि व्यवस्था नास्ति। अस्मिन् शरीरे अयम् आत्मा भवति, अपरस्मिन् शरीरे नास्ति इत्यपि नियमो नास्ति खलु। अतः अधुना अस्ति अधुना नास्ति इति वक्तुं न शक्यते इत्युच्यते आचार्यैः। इतः पूर्वं केचन मुक्ताः इत्ययम् अर्थः मिथ्या। तदुच्यते एकमेव शरीरं जीववत्, एकमेव शरीरं जीववत्, एकमेव शरीरमस्ति, एवम् एक एव जीवः अस्ति जीववत्। निर्जीवानि इतराणि शरीराणि, अवशिष्टानि शरीराणि सर्वाण्यपि निर्जीवानि इत्युच्यन्ते। तच्छरीरं किमिति न व्यवस्थितं। किं तच्छरीरम् इति नैव व्यवस्थितं, नैव ज्ञायते। एवम् आचार्यः ज्ञानस्य उपदेष्टा मिथ्या इत्युच्यते। आचार्यः ज्ञानस्य उपदेष्टा इत्ययम् अंशोऽपि मिथ्या एव। कुतः? अत्र निर्जीवे देहे उपदेष्टृत्वं कथं सिद्ध्यति? उपदेष्टृत्वं नाम चैतन्यधर्मः, चेतनधर्मः खलु। चेतनधर्मस्य उपदेष्टृत्वस्य निर्जीवे देहे कथम् अङ्गीक्रियते? अतः आचार्यो ज्ञानस्य उपदेष्टा मिथ्या, शास्त्रं च मिथ्या। अन्ततो गत्वा शास्त्रमपि मिथ्या एव तेषां पक्षे। अतः मिथ्याभूतेन शास्त्रेण, मिथ्याभूतेन आचार्येण मिथ्याभूतः अर्थः उपदिष्टः। तेन मिथ्याभूतेन ज्ञानेन अयं मुक्तो भवति इति वक्तव्यं। तर्हि सर्वम् असमञ्जसं भवति इति कृत्वा नैव अङ्गीक्रियते एवम्। अतः शास्त्रं च मिथ्या। एवं चेत् शास्त्रप्रमाता च मिथ्या। शास्त्रप्रमाता प्रमाणं मिथ्या चेत् प्रमाता अपि मिथ्या एव। मिथ्या। शास्त्रजन्यं ज्ञानं च मिथ्या। एवञ्च शास्त्रेण यद् प्राप्तं ज्ञानं तदपि मिथ्या एव। एतत् सर्वं मिथ्याभूतेनैव शास्त्रेण अवगम्यते। तर्हि तस्य प्रामाण्यं कथम् इति आचार्याः पृच्छेयुः अनन्तरम्। अतः मिथ्याभूतेनैव शास्त्रेण एतत् सर्वम् अवगम्यते इति वर्णयन्ति। एवञ्च एतैः किमुक्तं? निर्विशेषं ब्रह्म। तस्य ब्रह्मणः गुणाः नैव सन्ति, क्रिया न सन्ति। एवं परन्तु अज्ञान विजृम्भितं भवति। तेन अज्ञानेनैव जीवाः इति दृश्यन्ते। जीवाश्च बहवः न सन्ति, एक एव जीवः। तस्य जीवस्यापि शरीरं बहु नास्ति, एकमेव शरीरम्। अतः कः मुक्तः कः बद्धः इति वक्तुं नैव शक्यते। एवञ्च निर्देहे जीवे
अत्र अथवा निर्जीवे देहे आचार्यः उपदेष्टा उपदेश्यम् उपदिष्टः एवं रीत्या आचार्यत्वं शिष्यत्वम् इत्यादिकमपि नैव सिद्ध्यति तेषां पक्षे। अतः नैव अङ्गीक्रियते तैः। एतत् सर्वं कथं ज्ञातम् इति चेत् शास्त्रेणेव ज्ञातम् इति ते वर्णयन्ति। यदि अद्वैतपक्षिणाम् अभिप्रायः अत्र प्रकटीकृतः इत्युच्यते अत्र। तदनन्तरं भास्करवेदान्तिनः पक्षः, भेदाभेदवादिनः पक्षः अत्र निरूप्यते। अपरे तु अपगतपाप्मत्वादि समस्तकल्याणगुणोपेतमपि ब्रह्म तेनैव वाक्य अवबोधेन केनचित् उपाधिविशेषेण सम्बद्धं बध्यते मुच्यते च नानाविध मलरूप परिणामास्पदं चेति व्यवस्थिताः इति ते वदन्ति। अत्र मलशब्देन दोषरूपत्वम् उच्यते। अत्र द्वितीयश्लोके द्वितीयपादे एवम् उक्तं परं ब्रह्मैवाज्ञम् इत्यत्र अभिहितं खलु, तदेव अत्र उच्यते आचार्यैः परोपाद्यालीढं विवशम् इत्युच्यते। तद् अत्र आचार्यैः उच्यते भास्करवेदान्तिनां पक्षः। तैः अपगतपात्मत्वादि समस्तकल्याणगुणोपेतं ब्रह्म इति अङ्गीक्रियते, परन्तु तेनैव वाक्य अवबोधेन तत्त्वमसि इत्यादि वाक्यजातेनैव ज्ञानम् आगतम्। किमिति ज्ञानम् अवगतम् इति चेत् स्वतः अपगतपापत्वादियुक्तमेव ब्रह्म, तथापि ऐक्योपदेशः अस्ति। तत्त्वमसि अयमात्मा ब्रह्म अहं ब्रह्मास्मि इत्यादि वाक्यजातेन ऐक्योपदेशः लब्धः भवति। अतः तद् अन्यदानुपपत्य उपाधिसम्बन्धः अस्माभिः अभ्युपगतः इत्युच्यते। अतः तेनैव वाक्यावबोधेन केनचित् उपाधिविशेषेण, अत्र उपाधिः अविद्या वा स्यात्, यत्किमपि अस्तु नाम, परन्तु उपाधिः अङ्गीकृतः। उपाधिश्च सत्यः इति तेषां पक्षे। पारमार्थिकः उपाधिः इत्युच्यते, परमार्थत्वेन अङ्गीकृतः। अतः उपाधिसम्बन्धस्य सत्त्वात् अत्र देवमनुष्यादि उपाधिः अस्ति। देवमनुष्यादि उपाधीनां सत्त्वात् बन्धमोक्षव्यवस्था अङ्गीक्रियते। अयं बद्धः अयं मुक्तः इति सम्बद्धं बध्यते मुच्यते च इति अङ्गीक्रियते। अतः ब्रह्मैव उपाधिसम्बद्धं, तेन उपाधिना नानाविध मलरूपपरिणामास्पदं च दोषरूपपरिणामास्पदं भवति इत्युच्यते चेति व्यवस्थिताः इति। अतः तैः किमुक्तम् अपगतपाप्मत्वादि गुणाः नैव अङ्गीकृताः अद्वैतिभिः, परन्तु किमङ्गीकृतम् इति चेत् निर्गुणं ब्रह्म निर्विशेषं ब्रह्म इत्येव अङ्गीकृतं तैः। अधुना तु गुणाः अङ्गीकृताः, परन्तु जीवस्वरूपैक्यं स्वाभाविकं भवति। तर्हि भेदः पारमार्थिकेन उपाधिना भवति इति तैः भास्करवेदान्तिभिः उच्यते। एतद् उपाधिसम्बन्धेनैव अयं विषयः जीवब्रह्मणोः ऐक्यम् अत्र स्वाभाविकम्, परन्तु अचेतन ब्रह्मणोः नाम अचित् ब्रह्मणोः भेदस्तु अभेदस्तु भेदः स्वाभाविकः, अभेदः औपाधिकः इति वदन्ति। अभेदः औपाधिकः, अत्र तु विपरीतं। जीवब्रह्मणोः
भेदः औपाधिकः ऐक्यं तु स्वाभाविकम् इत्येव तैः अङ्गीकृतम् चित् ब्रह्मणोस्तु एवं भवति इति उपाधिस्तु परमार्थः इति एवं भास्करमते अनुवादः अत्र कृतः अधुना यादवप्रकाशानां पक्षः कीदृशः इति चेत् तत्र उच्यते अन्ये पुनः ऐक्यावबोध याथात्म्यं वर्णयन्तः नाम स्वरूपैक्यं तत्त्वमस्यादिवाक्यजन्य ज्ञानं भवति अतः ऐक्यावबोध याथात्म्यं वर्णयन्तः ते तद् अङ्गीकुर्वन्त्येव परन्तु स्वाभाविक निरतिशय अपरिमित उदारगुणसागरं ब्रह्मैव बहु कल्याणगुणोपेतं भवति इत्युच्यते ये कल्याणगुणाकरत्वं च स्वाभाविकं भवति इत्यपि तेतैः अङ्गीकृतम् ब्रह्मैव सुर नर तिर्यक् स्थावर नारकी स्वर्गी अपवर्गी चेतनेषु स्वभावतः विलक्षणं नाम नरके विद्यमानाः एवं स्वर्गे विद्यमानाः एवं अपवर्गे मोक्षे विद्यमान परमपदे विद्यमानाः चेतनाः तेषु स्वभावतः विलक्षणम् अविलक्षणं च स्वभावतः विलक्षणं भवति अविलक्षणं च भवति अविलक्षणं च वियदादि नानाविध मलरूप परिणामास्पदं चेति प्रत्यवतिष्ठन्ते एवं ते अङ्गीकुर्वन्ति नाम भेदः औपाधिकः इति नैव वक्तव्यम् उभयत्र भेदः स्वाभाविक एव तैः अङ्गीकृतः परन्तु ब्रह्मैव एवं भवति इति ब्रह्मण एव दोषास्पदत्वं ब्रह्मण एव गुणास्पदत्वं इति ते अङ्गीकुर्वन्ति ह्यः एव उक्तं शक्तित्रयं ब्रह्मणः अस्ति इत्युक्तं तच्च चित्शक्तिः अचित्शक्तिः ईश्वरशक्तिः इति एतत् शक्तित्रयमपि अत्र ब्रह्मणि अस्ति तदेव एवं त्रिधा विभक्तम् इत्युच्यते एवञ्च ब्रह्मैव शुभास्पदं ब्रह्मैव अशुभास्पदं च भवति यदि यादवप्रकाशैः अङ्गीकृतं भवति एवं अद्वैत भास्कर भेदाभेदवाद एवं यादवप्रकाशाभिमत परिणामवादः एतत् अस्माकमपि परिणामवाद एव परन्तु अन्यथा अस्माभिः अङ्गीक्रियते अनन्तरं तद् उपपाद्यते अत्र एवमस्ति एतेषां भेदः इति अतः संक्षेपतः त्रयाणामपि निरसनीयानां मतानां सारः अभिहितः भवति अधुना सिद्धान्तः प्रारप्स्यते अधुना किम् अवकाशः कल्प्यते वा आचार्याः श्रीमतां विरामः अपेक्षते चेत् स्वीक्रियताम् केन्तं कालं मया वक्तव्यम् इति उच्यते चेत् तदनुगुणम् इदानीं विरामकालः 5 निमेषपर्यन्तम् आरम्भं कुर्मो वा अवकाशं स्वीकुर्मः 5 निमेषानन्तरं पुनः कक्ष्या अधुना अत्र त्रयः पक्षाः प्रतिपादिताः तेषु प्रथमपक्षे अद्वैतपक्षे ये दोषाः सन्ति तान् दोषान् अत्र आचार्याः प्रतिपादयन्ति तत्र प्रथमपक्षस्य श्रुत्यर्थपर्यालोचनपरा दुष्परिहरान् दोषान् उदाहरन्ति इति अत्र उदाहरन्ति इति क्रियापदमस्ति उदाहरन्ति इत्यनेन द्वितीयश्लोके स विजयते यामुनमुनिः इत्युक्तम् अतः
भगवती आवनमुनयः सिद्धित्रये उदाहरन्ति इति अन्वयः ज्ञातव्यः। दुष्परिहारान् दोषान् उदाहरन्ति ते कीदृशाः श्रुत्यर्थपर्यालोचनपराः ते। अत्र एतेषाम् अद्वैतिनां पक्षे प्रधानं वाक्यं भवति तत्त्वमसि इति वाक्यम्। अत्र तत् त्वम् असि इति त्रीणि पदानि तत्र सन्ति। तत्र तच्छब्दः पूर्वपरामर्शी भवति। सर्वत्र सर्वनामशब्दाः सर्वेपि पूर्वपरामर्शने एव भवन्ति। एवञ्च प्रकृतपरामर्शी तच्छब्दः। तेन तच्छब्देन ये ये कल्याणगुणाः सङ्गृहीताः भवन्ति इति पश्यन्तु। यदि आचार्याः प्रतिपादयन्ति अत्र किमिति नाम अत्र सद्विद्या एव प्रधानविद्या ब्रह्मविद्यासु सदैव सौम्येदमग्र आसीत् एकमेव अद्वितीयम् इति वाक्यमेव प्रधानं विधिवाक्यम् इत्युच्यते सिद्धान्ते। सर्वेषु मतेषु अयमेव विधिः इत्युच्यते। अत्र इयं च विद्या सृष्टिप्रकरणे आम्नाता भवति। अतः सृष्टिः विपुलतरा अत्र उपन्यस्ता भवति। एवञ्च सृष्टि अनुगुणं ये कल्याणगुणाः अपेक्षिता भवन्ति ते सर्वेपि प्रकरणान्तरस्थाः अपि अत्र गृह्यन्ते इत्युच्यते आचार्यैः। कथं नाम प्रकृतपरामर्शी तच्छब्दावगत स्वसङ्कल्पकृत इति। अत्र आरम्भः कीदृशः इति चेत् तदैक्षतबहुस्यां प्रजायेय इत्यस्ति। तद् ऐक्षत अतः स्वसङ्कल्पकृतः इति सङ्कल्पः तत्र अभीतः। तेन निमित्तकारणत्वम् उक्तम् इति। अनन्तरं बहुस्यां प्रजायेय इत्यस्ति। बहुस्याम् इत्यनेन उपनिषद्भाष्यकारैः एवम् अनुगृहीतम्। बहुस्यां यदि व्यष्टिसृष्टिः अभीता तदर्थं प्रजायेय इति प्रकर्षेण जायेय तत्र समष्टिसृष्टिः। अत्र अर्थक्रमः अङ्गीकृतः मीमांसकवत्। बहुस्यां बहुभवनसङ्कल्पपूर्वक समष्टिसृष्टिः इति नाम व्यष्टिसृष्टिसङ्कल्पः प्रथमम् तदर्थं समष्टिसृष्टिः इति। एवञ्च प्रथमं व्यष्टिसृष्टिः सङ्कल्पिता तदनन्तरं तदर्थं समष्टिसृष्टिः प्रजायेय इति। एवं बहुस्यां प्रजायेय इति वाक्येन अत्र उपादानकारणत्वम् उक्तं भवति। तदैक्षत इत्यनेन निमित्तकारणत्वम् उक्तं भवति। एवञ्च अभिन्ननिमित्तोपादानम् अत्र प्रतिपादितम् इत्यर्थः। एवञ्च प्रकृतपरामर्शी तच्छब्दावगत स्वसङ्कल्पकृत किं किं जगत् उदय विभव विलयादयः। विभवः जगदुदयः जगदुदयो नाम सृष्टिः। विभवः नाम नियाम्यम् अर्थात् सत्ता इत्यर्थः स्थितिः। अनन्तरं विलयशब्देन प्रलयः उच्यते। अत्र आदिशब्देन अन्तःप्रवेशः अनुप्रवेशः एवं नियमनं यत् सर्वं गृह्यते। एतत् तदैक्षतबहुस्यां प्रजायेय इत्यारभ्य अनन्तरं सन्मूलाः सौम्य इमाः सर्वाः प्रजाः सदायतनाः सत्प्रतिष्ठाः इत्यादिभिः पदैः प्रतिपादिता। सन्मूलाः सदायतनाः सत्प्रतिष्ठाः। अत्र जगदुदयः सन्मूलाः सदायतनाः अत्र प्रलयः सत्प्रतिष्ठाः इत्यनेन विभवः एतत् सर्वम् अत्र उक्तं भवति। इत्यादिभिः पदैः
प्रतिपादिताः तत्सम्बन्धितया एतत् सृष्टि अनुबन्धितया सम्बन्धितया प्रकरणान्तरनिर्दिष्टाः सर्वशाखाप्रत्ययन्यायेन अत्र प्रकरणान्तरनिर्दिष्टाः सर्वेपि धर्माः अत्र सङ्गृह्यन्ते इत्युच्यते। कुत इति चेत् अतः सर्वशाखाप्रत्ययन्यायः मीमांसकैः अङ्गीकृतः। अग्निहोत्रं जुहोति इति वाक्यमस्ति। बहुषु स्थलेषु अथवा बह्वीषु शाखासु अग्निहोत्रं जुहोति इदं वाक्यं श्रुतं भवति। सर्वमपि एकत्र क्रोडीकृत्य अग्निहोत्रहोमः विधीयते इत्येव अङ्गीक्रियते। सर्वशाखाप्रत्ययन्यायः इत्युच्यते। एवं तन्न्यायेन अत्र सृष्ट्युपयुक्ताः कल्याणगुणाः अत्र गृह्यन्ते इति। ते के इति चेत् सर्वज्ञता, सर्वशक्तित्वं, सर्वशक्तित्व, सर्वेश्वरत्व, सर्वप्रकारत्व, समाप्यधिक निवृत्ति, सत्यकामत्व, सत्यसङ्कल्पत्व, सर्व अवभासकत्वादि अनवधिकातिशय असङ्ख्येय कल्याण गुणगणाः इति। यः सर्वज्ञः सर्ववित् इति मुण्डकोपनिषदि श्रूयते। एवं पराशक्तिः विविधैव श्रूयते, स्वाभाविकी ज्ञानफलक्रिया च इति सर्वशक्तित्वम्। एवं सैषोऽस्य जगतः नित्यमेव नान्यो हेतुर्विद्यते ईशनाय इत्यपि श्रूयते। अतः सर्वेश्वरत्वमपि अस्ति। अनन्तरं सर्वप्रकारत्वम् इत्यपि उच्यते। सर्वप्रकारत्वं च सर्वश्रुतिसमधिगतं तत्। अनन्तरं समाप्यधिकनिवृत्तिः न तत्समश्चापि अधिकस्य दृश्यते इति अस्ति। एवं सत्यकामत्वं, सत्यसङ्कल्पत्वम्, अयमंशः अपगतपाप्मवाक्ये एव अष्टगुणक बोधक दहरवाक्ये एव प्रतिपादितः। सत्यकामत्व, सत्यसङ्कल्पत्व, अवभासकत्वं, तस्य भासा सर्वमिदं विभाति इति कठोपनिषत्सु अत्र उक्तं भवति। अतः सर्वाभासकत्वादि अनवधिकातिशय असङ्ख्येय कल्याण गुणगणाः। एकैकस्मिन् गुणे गणाः सन्ति, तदनुबन्धिनः गुणाः बहवः सन्ति इति प्रतिपाद्यते। एवम् अमलत्वम् अपगतपाप्मशब्देन उच्यते। अपगतपाप्मा इत्यादि अनेक वाक्य अवगत निरस्त निखिलदोषता च सर्वे तस्मिन् पक्षे विहन्यन्ते इति। नाम स्वरूपनिरूपकधर्मत्वेन ये अङ्गीकृताः, एवं निरूपित धर्मविशेषणत्वेन, निरूपितस्वरूपविशेषणत्वेन ये धर्माः अङ्गीकृताः, अतः स्वरूपनिरूपकधर्माः निरूपितस्वरूपगुणाश्च ये सन्ति ते सर्वेपि अत्र सङ्गृहीताः भवन्ति। तेषां गुणानां अद्वैतपक्षे तु नैव अन्वयः भवति। कुतः निर्विशेषं ब्रह्म इति उच्यते चेत् सृष्टिः कथम् अङ्गीक्रियते? सृष्टिः नाम एका प्रवृत्तिः। एकस्मिन् व्यापारे प्रवृत्तिरेव खलु। अतः प्रवृत्तिरेव नास्ति ब्रह्मणः, तर्हि सृष्टौ कथं प्रवर्तते ब्रह्म? एवं तदुपयुक्ताः धर्माः तत्र उच्यते खलु, सोष्णदे सर्वान् कामान् सह ब्रह्मणा विपश्चिता इत्यस्ति। तत्र विपश्चित्वम् इत्युक्तं। विपश्चित्वं नाम सर्वज्ञत्वं। सर्वज्ञत्वं च सृष्टि औपयिकं भवति। तत् सः गुणः सृष्टि औपयिकं। कुतः इति चेत् सर्वान् जीवान् विभज्य तत्तत् जीव कर्मानुगुणं सृष्टिः अत्र विधीयते भगवता। एवञ्च सृष्टि औपयिकं विशेषणं भवति विपश्चित्वम् इति। एवञ्च सर्वज्ञत्वं सृष्टि औपयिकमेव खलु भवति। एवं सर्वशक्तित्वमेव अपि एवमेव खलु भवति। तद् नास्ति इति कथं वक्तुं शक्यते? अतः सर्वे
तस्मिन् पक्षे अद्वैतपक्षे विहन्यन्ते विरुद्धा भवन्ति विरुध्यन्ते इत्यर्थः। अतः विरुध्यन्ते तेषां पक्षे तेषां कथं तत्र अन्वयो भवति। कथं तेषां गुणानाम् अत्र तेषां गुणानां कथं तत्र भवति इत्युच्यते। अतः श्रीदेव सम्यक् श्रूयते आचार्य। आमाचार्याः सम्यक् श्रूयते। श्रीदेव यतः मध्ये फोन् आगतम् अतः विपरीतं जातम्। क्षमध्वं किमपि न ज्ञायते। आचार्याः मूट् कृतम् अन्म्यूट् कुर्वन्तु। श्रीदेव श्रूयते। अधुना एवञ्च भगवतः कल्याणगुणाः सृष्टिप्रकरणे आम्नाताः भवन्ति। तेषां कल्याणगुणानाम् अनङ्गीकारे सति अत्र विरोधः भवति, सृष्टिरेव नैव भवति। अतः एतेषां पक्षे निर्विशेषं ब्रह्म इति तैः प्रतिज्ञातम्। निर्विशेषं ब्रह्म इति प्रतिज्ञाते सति तत्र तच्छब्देन ये गुणाः स्वप्रकरण आम्नाताः एवं प्रकरणान्तराम्नाताश्च भवन्ति ते सर्वे विरुध्यन्ते तेषां पक्षे इति अत्र एवं भवति अस्माकं समाधानं सामान्यतः। अतः श्रुतिविरोधः तेषां पक्षे दुष्परिहरः इत्युक्तम्। परन्तु ते अन्यथा आक्षिपन्ति। अत्र एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा तत्र अस्ति। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा अनुगुणम् अत्र ब्रह्म निर्विशेषम् इत्येव अङ्गीकार्यम्। अखण्डैकरसं ज्ञानैकरसं ब्रह्मैव अस्ति इत्येव अङ्गीकार्यम् यदि ते आक्षिपन्ति। अत्र पश्यन्तु, अतस्य उपक्रमेऽपि एकविज्ञानेन सर्वविज्ञानमुखेन कारणस्यैव सत्यतां प्रतिज्ञाय। अत्र वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति कारणस्य मृद एव सत्यत्वम् अङ्गीकृतम्। घटादीनां तु केवलं वाचारम्भणमात्रं व्यवहारमात्रं न तु सत्यत्वम् इत्येव तत्र उक्तम्। एवञ्च अत्रापि कारणं ब्रह्मैव सत्यम्, अवशिष्टं सर्वं मिथ्या एव इति अत्र आक्षिप्यते। सत्यतां प्रतिज्ञाय तस्य कारणभूतस्यैव ब्रह्मणः सत्यताम् विकारजातस्य च असत्यतां मृद्दृष्टान्तेन दर्शयित्वा, मृद्दृष्टान्तेन अत्र प्रतिपादितम्। अतः सत्यभूतस्यैव ब्रह्मणः सदैव सौम्य इदमग्र आसीत् एकमेव अद्वितीयम् इति सजातीय विजातीय निखिल भेद निरसनेन अत्र तैः किमुच्यते? सदैव आसीत्, एकमेव आसीत्, अद्वितीयमासीत्,
अग्रे आसीत् इति एकमेव आसीत् सदैव आसीत् अत्र एवकारद्वयमस्ति सदैव अस्ति आसीत् एकमेव आसीत् इति एवकारद्वयम् एवकारेण अन्ययोगव्यवच्छेदेव भवति खलु अतः अन्यः कोऽपि नासीत् ब्रह्मैव आसीत् इतरः सर्वं कल्पितं मिथ्याभूतम् इत्येव तत्र उच्यते इति तेषां पक्षः अत्र अतः सदैव समम्येदमग्रासीत् एकमेव अद्वितीयम् इति सजातीयभेदोऽपि निरस्तः विजातीयभेदोऽपि निरस्तः अतः सजातीय विजातीय निखिलभेद निरसनेन निर्विशेषतैव प्रतिपादिता अतः अद्वितीयम् इत्यनेन गुणतोऽपि सद्वितीयतां न सहते इत्येव खलु अर्थः अतः गुणोऽपि नास्ति विशेषोऽपि नास्ति अतः निर्विशेषं ब्रह्म इत्येतदेव सत्यम् इति तेषां पक्षः एतच्चोदकानि प्रकरणान्तरवाक्यान्यपि सत्यं ज्ञानपदन्तं ब्रह्म इति वाक्यं शोधकवाक्यानि इत्युच्यन्ते निष्कलं निष्क्रियं निर्गुणं निरञ्जनं विज्ञानम् आनन्दम् इत्यादीनि सर्व विशेष प्रत्यनीक एकाकारतां बोधयन्ति इति अतः एकाकारत्वमेव बोध्यते एकाकारत्वं नाम किं ज्ञानैकाकारत्वम् इतरत् किमपि नास्ति इत्युच्यते अत्र तदेव अत्र सत्यं ज्ञानमनन्दं ब्रह्म इत्यनेन वाक्येनापि ह्यः एव उक्तं सत्यत्वं ज्ञानत्वम् अनन्तत्वम् एतत्त्रयमपि पदत्रयमपि किं बोधयति इति चेत् निर्विकारं ब्रह्म इत्येव बोधयति स्वप्रकाशं ब्रह्म इति एवं परिच्छेदरहितं ब्रह्म इत्येव बोधयति इति एवं निष्कलं निष्क्रियम् इत्यनेन निष्कलं निरवयवं निष्क्रियं क्रियारहितं क्रियाशून्यं निर्गुणं गुणशून्यं निरञ्जनं तस्मिन् लेपः कोऽपि नास्ति इत्युच्यते अतः निरवध्यम् इत्यर्थः एवं विज्ञानैकरसम् आनन्दैकरसं च इत्यादीनि सर्व विशेष प्रत्यनीक एकाकारतां विशेष प्रत्यनीक एकाकारः कः ज्ञानैकाकारः स एव अत्र बोध्यते इति बोधयन्ति न च एक आकार बोधने एकाकारता बोधने पदानां पर्यायता तर्हि पर्यायत्वं स्यात् खलु अत्र सत्यं ज्ञानम् अनन्तं विज्ञानम् आनन्दम् एवं रीत्या इमानि पदानि सन्ति एकाकार एव बोध्यते इति भवद्भिः उच्यते एवम् उच्यते चेत् पर्यायत्वं स्यात् घटः कुम्भः हस्तः करः इति उच्यते चेत् हस्तकरशब्दयोः पर्यायत्वं घटकुम्भशब्दयोः पर्यायत्वम् एवमेव सर्वेषां पदानामपि पर्यायत्वं स्यात् तर्हि एकेनैव पदेन अलं किमर्थम् इमानि बहूनि पदानि अतः प्रवृत्तिनिमित्तं वक्तव्यं खलु एकैकस्य पदस्यापि प्रवृत्तिनिमित्तं वक्तव्यं प्रवृत्तिनिमित्तम् उच्यते चेत् तदानीं भेदः अवर्जनीयः भेदः अवर्जनीयश्चेत् सविशेषणत्वं सविशेषं ब्रह्म इत्येव अङ्गीकार्यं न तु निर्विशेषं ब्रह्म इति अतः पर्यायत्वं स्यात् खलु इति चेत् तत्र समाधिः एकत्वेपि वस्तुनः सर्वविशेष प्रत्यनीकता उपस्थापनेन सर्वपदानाम् अर्थवत्वात् इति ह्यः एव उक्तम् अत्र सत्यशब्देन जडवस्तुजातं सर्वं व्यावृत्तं भवति इत्युच्यते जडवस्तुजातं सर्वं व्यावृत्तम् इति उच्यते चेत्
कोऽर्थः सर्वमपि जडवस्तु स्वप्रकाशं ब्रह्म भवति अतः तत्र जडवस्तुनः व्यावृत्तं ब्रह्मस्वरूपं स्वयं प्रकाशम् इत्युक्तं भवति एवञ्च ब्रह्मस्वरूपमेव तत्र उक्तं प्रत्यनेक आकारः ब्रह्मस्वरूपमेव अनेन पदेन प्रतिपादितं सत्यशब्देन एवं ज्ञानशब्देन आनन्दशब्देन परिच्छिन्नवस्तुनः व्यावृत्तं ब्रह्मस्वरूपम् अस्वयं प्रकाश वस्तुनः ब्रह्मस्वरूपं व्यावृत्तं भवति एवं जडवस्तुनः ब्रह्मस्वरूपं व्यावृत्तं भवति अतः व्यावृत्तं प्रत्यनेकं स्वरूपं ब्रह्मस्वरूपमेव तत्स्वरूपम् एकाकारमेव भवति तच्च स्वयं प्रकाश ज्ञानैकाकारं भवति एतदेव अत्र उच्यते इत्यर्थः अतः सर्वेषामपि पदानां पर्यायत्वं नैव भवति अर्थवत्वमेव भवति प्रवृत्तिनिमित्तमपि तत्र सम्भवत्येव अतः इयांश विशेषः अत्र श्रीमति भाष्ये जिज्ञासाधिकरणे महापूर्वपक्षे एवम् अभिहितं किमिति नाम तेषां पक्षे अद्वैतिनां पक्षे सर्वेषामपि पदानां लक्षणा अङ्गीकृताः सिद्धान्ते तु सर्वेषां पदानां मुख्यार्थत्वमेव अङ्गीकृतं तेषां पक्षे तु लक्षणार्थत्वमेव तत्रैव तदेव तत्र प्रतिपादितं किमिति नाम प्राभाकरमीमांसकाः सन्ति ते कार्यार्थवादिनः इति अपूर्वकार्यार्थवादिनः इति तेषां मतं तेषां व्यवहारः भवति अपूर्वकार्यार्थवादिनो नाम यत्किमपि वैदिकं कर्म अनुष्ठितं चेत् तेन अपूर्वं जायते इति अपूर्वं जायते चेत् तत् पदस्यैव स्वर्गकामो यजेत इति उच्यते चेत् स्वर्गकामपदेनापि अपूर्वं जायते एवं यजेत इत्यनेनापि अपूर्वं जायते एवं वैदिकपदानि वैदिकपदेष्वपि विधायकवाक्यानि तत्र विधिपदानि यजेत निर्वपेत् आलपेत जुहोति जुहुयात् एतादृशानि पदानि एतेषां सर्वेषामपि अपूर्वकार्यार्थप्रतिपादकत्वमेव मुख्यार्थत्वमिति अङ्गीकृतं तर्हि वैदिकपदानामेव अपूर्वकार्यार्थप्रतिपादकत्वं तर्हि लौकिकपदानां कथम् इति चेत् सर्वेषामपि पदानां लक्षणा भवति केवलं कार्यार्थप्रतिपादकत्वम् इति लक्षणा भवति इति प्राभाकरमीमांसकैः अङ्गीकृतम् तत्र सर्वपदानां लक्षणा लौकिकपदानां सर्वेषामपि पदानां लक्षणा अङ्गीकृता तैः अयं च पक्षः अद्वैतिभिः महापूर्वपक्षे उदाहृतः अतः सर्वपदानां वा एकस्य पदस्य वा लक्षणा तात्पर्यविरोधे सति अङ्गीकार्या एव तात्पर्य अविरोधे लक्षणा नैव अङ्गीक्रियते अत्र गङ्गायां मत्स्यः इत्युच्यते तदानीं गङ्गापदस्य लक्षणा नैव भवति गङ्गाशब्दस्य गङ्गाप्रवाहः इत्येव अर्थः परन्तु गङ्गायां घोषः इति उच्यते चेत् तदानीं गङ्गापदस्य प्रवाहार्थकत्वं नैव सम्भवति यतः घोषः गङ्गाप्रवाहे गच्छति अतः गङ्गातीरे घोषः इति अङ्गीक्रियते एवञ्च यत्र तात्पर्यविरोधः भवति तात्पर्यविरोधे सति तत्र लक्षणा अङ्गीक्रियते शास्त्रकारैः तात्पर्यविरोधः न भवति चेत् लक्षणा नैव अङ्गीक्रियते अत्र तात्पर्यविरोधः भवति तत्त्वमसि इत्यनेन निर्विशेषं ब्रह्म इति अङ्गीकृतम् तदनुयायी च निर्गुणं ब्रह्म निरञ्जनं ब्रह्म विज्ञानं ब्रह्म निष्कलं ब्रह्म निष्क्रियं ब्रह्म इत्येवादीनि वाक्यानि उपलभ्यन्ते
एतैः वाक्यैः ब्रह्म निर्विशेषम् इति प्रतिपादितम्। अतः तदनुगुणमेव तत्त्वमसि इत्यत्रापि तच्छब्देन निर्गुणं ब्रह्म निर्विशेषं ब्रह्म इत्येव अङ्गीकार्यम्। अतः सत्यं ज्ञानानन्दं ब्रह्म इत्यत्रापि एवमेव अङ्गीकार्यम्। एवम् अङ्गीक्रियते चेत् सत्यशब्दस्य सत्यत्वप्रतिपादकत्वं ज्ञानत्वप्रतिपादकत्वम् अनन्तत्वप्रतिपादकत्वम् अङ्गीक्रियते चेत् तदानीं पर्यायत्वं न भवति, प्रवृत्तिनिमित्तभेदः भवति। अतः प्रत्यनीकाकारत्वम् अङ्गीकार्यम्। प्रत्यनीकाकारप्रतिपादनं तावत् लक्षणया उच्यते। एवञ्च सर्वपदानां लक्षणा अङ्गीक्रियते, तेन दोषः नैव भवति, शास्त्रकारैः अङ्गीकृत एव। अतः अत्र विरोधो नास्ति इति तेषाम् अभिप्रायः। एवञ्च अत्र निर्विशेषं ब्रह्म इत्येव साधु। अतः भवता यदुक्तं शाकान्तरन्यायेन सर्वेपि कल्याणगुणाः अत्र अङ्गीकार्याः इत्युक्तं तन्नैव। यतः तत्प्रत्यनीकपरत्वेनैव अङ्गीक्रियते इति कृत्वा निर्विशेषं ब्रह्म ज्ञानैकरसं ब्रह्म स्वयं प्रकाशम् इत्येव अङ्गीकार्यम् इति तेषाम् आक्षेपः। तत्र समाधिः अधुना उच्यते नैतदेवम्। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उक्ता सत्यं, परन्तु एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा तावत् सत्यत्वमिथ्यात्वरूपम् इति केन उक्तं? कुत्रापि अस्ति वा? एवं नास्ति। तत्र किमुक्तं? वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इत्येव उक्तम्। विकारः घटादयः, घटादीनां विकारत्वम् अङ्गीक्रियते। विकारत्वं नाम कार्यत्वं सत्यं, परन्तु कार्यत्वम् अस्ति। घटादीनां मिथ्यात्वं केन उक्तं? मिथ्यात्वं केनापि न उक्तम्। अनन्तरम् आचार्याः एव वक्ष्यन्ति किमिति नाम, अत्र श्रुतौ तदैक्षत इत्येव अस्ति, व्यवर्तत इति अस्ति वा? एवं भवता विवर्तवादः अङ्गीकृतः, परन्तु परिणामाद् इत्येव सूत्रकारः प्रकृत्यधिकरणे वदति। अतः अत्र एवमेव सूत्रकार अभिमतः श्रुत्यभिमतस्य पक्षः भवति। तत्र मिथ्यात्वम् इति भवता कथमुच्यते? तदुच्यते एकविज्ञानेन सर्वविज्ञाने सर्वस्य मिथ्यात्वे सर्वस्य ज्ञातव्यस्य अभावात् न शेष्यति। तर्हि यदि मिथ्याभूतस्य मिथ्याभूतमेव उपादानं स्यात्, तर्हि सर्वं मिथ्या, अतः ज्ञातव्यं किमपि नास्ति। तेन किं पृष्टम्? एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा एव कृता। अतः सर्वं निर्णयं विज्ञातं स्यात् इत्युक्तं। यथा सौम्य एकेन मत्पिण्डेन इत्येवमेव येनाश्रुतं श्रुतं भवति, अमतं मदम् अविज्ञातं विज्ञातं स्यात् इत्येव प्रश्नः भवति। तत्र ज्ञातम् अज्ञातं, ज्ञातेन अज्ञातमपि ज्ञातं स्यात् इत्येव। यदि सर्वं मिथ्याभूतं भवेत् तर्हि ज्ञातव्यं किं भवति? भवतां पक्षे किमपि नास्ति। अतः एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा कथं शेष्यति, कथं सिद्ध्यति इति पृच्छन्ति आचार्याः। सर्वस्य ज्ञातव्यस्य अभावात् न शेष्यति। यतः सत्यत्वमिथ्यात्वयोः एकता प्रसक्तिर्वा सत्यं वा मिथ्या भवेत्, मिथ्या वा सत्यं भवेत्। अतः एकता प्रसक्तिर्वा, अपि तु एकविज्ञानेन सर्वविज्ञानं सर्वस्य तदात्मकत्वेनैव सत्यत्वे सिद्ध्यति। परमात्मात्मकत्वम् अङ्गीकार्यम्। एवम् अङ्गीक्रियते चेदेव अत्र सत्यत्वं भवति, सर्वं सत्यत्वं भवति। सर्वं सत्यं भवति चेत् सर्वं ज्ञातुं शक्यते। अतः परमात्मनः ज्ञाने आगते सति इतरेषामपि तत्कार्याणां
तदात्मकानां सर्वेषां वस्तूनां ज्ञानं भवति। अतः एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा अस्मत् सिद्धान्ते शेष्यति, भवतां सिद्धान्ते तु नैव शेष्यति। यदि अत्र अभिहितः अस्मत् गुरुपरम्परायै नमः। अत्र सन्देहाः सन्ति चेत्, प्रश्नाः सन्ति चेत् कृपया बोधयन्तु, अहम् अवगच्छामि। नास्ति वा? आचार्यः नास्ति इति मन्ये। हा? नास्ति इति मन्ये। सरि। तर्हि अत्र विरामः स्वीक्रियते। श्वः मध्याह्ने 3 पुनः कक्षा भविष्यति। धन्यवादाः। धन्यवादाः। प्रणामाश्च।